अथ बोधिपरिणामना नाम दशमः परिच्छेदः। बोधिचर्यावतारं मे यद्विचिन्तयतः शुभं तेन सर्वे जनाः सन्तु बोधिचर्याविभूषणाः। सर्वासु दिक्षु यावन्तः कायचित्तव्यथातुराः ते प्राप्नुवन्तु मत्पुण्यै सुखप्रामोद्यसागरान्। आसंसारं सुखज्ञानिर्मा भूत्तेषां कदाचन बोधिसत्त्वसुखं प्राप्तं भवत्वविरतं जगत्। यावन्तो नरकाः केचित् विद्यन्ते लोकधातुषु सुखावतिसुखामोद्यैर्मोदन्तं तेषु देहिनः। शीतार्ताः प्राप्नुवन्त्युष्णम् उष्णार्ताः सन्तु शीतलाः बोधिसत्त्वमहामेघ सम्भवैर्जलसागरैः। असिपत्रवनं तेषां स्यान्नन्दनवनद्युति कूटशाल्मलिवृक्षाश्च जायन्तां कल्पपादपाः। कादम्बकरण्डवचक्रवाक हंसादिकोलाहलरम्यशोभै सरोभिरुद्दाम सरोजगन्धैर्भवन्तु हृद्या नरकप्रदेशाः। शृङ्गारराशिर्मणिराशिरस्तु तप्ता च भूस्फाटिककुट्टिमं स्यात् भवन्तु सङ्घातमहीधराश्च पूजाविमाना सुगतप्रपूर्णः। अङ्गारतप्तोपलशस्त्रवृष्टि रद्यप्रभृत्यस्तु च पुष्पवृष्टिः तत्सहस्रयुद्धं च परस्परेण क्रीडार्थमद्यास्तु च पुष्पयुद्धम्। पतितसकलमांसः कुन्दवर्णास्ति देहः दहनसमजलायां वैतरण्यां निमग्नः। मम कुशलबलेन प्राप्तदिव्यात्मभावः सह सुरवनिताभिः सन्तु मन्दाकिनीस्थः। त्रस्ता पश्यन्त्वकस्मादिह यमपुरुषः काकगृध्राश्च घोरः ध्वान्तं ध्वस्तं समन्तात् सुखरतिजननी कस्य सौम्या प्रभेयम्। इत्यूर्ध्वं प्रेक्ष्यमाणा गगनतलगतं वज्रपाणिं ज्वलन्तं दृष्ट्वा प्रामोद्यवेगाद्व्यपगतदुरिता यन्तु तेनैव सार्धम्। पतति कुसुमवृष्टिर्गन्धपानीयमिश्रा शमितरकरवह्निं दृश्यते नाशयन्ती। किमिदमिति सुखेनाह्लादितानाम् अकस्मात् भवतु कमलपाणेर्दर्शनं नारकाणाम्। आयातायात शीघ्रं भयमपनयत भ्रातरो जीविता स्मः सम्प्राप्तोऽस्माकमेष ज्वलदभयकर कोऽपि चिरीकुमारः। सर्वं यस्यानुभावाद्व्यसनमपगतं प्रीतिवेगाः प्रवृत्तः जातं सम्बोधिचित्तं सकलजनपरि
त्राणमाता दया च पश्यन्त्वेनं भवन्तः सुरशतमुकुटैरर्च्यमानाङ्घ्रिपद्मं कारुण्यादार्द्रदृष्टिं शिरसि निपतितानेकपुष्पौघवृष्टिम् कूटागारैर्मनोज्ञैस्तुतिमुखरसुरस्त्रीसहस्रोपगीतैर्दृष्ट्वाग्रे मञ्जुघोषं भवतु कलकल साम्प्रतं नारकाणाम् इति मत्कुशलैः समन्तभद्रप्रमुखानावृतबोधिसत्त्वमेघान् सुखशीतसुगन्धवातवृष्टिन् अभिनन्दन्तु विलोक्य नारकास्ते साम्यन्तु वेदनास्तीव्रा नारकाणां भयानि च दुर्गतिभ्यो विमुच्यन्तां सर्वदुर्गतिवासिनः अन्योन्यभक्षणभयं तिरस्सामपगच्छतु भवन्तु सुखिनः प्रेता यथोत्तरकुरौ नरः सन्तर्प्यन्तां प्रेताः स्नाप्यन्तां शीतला भवन्तु सदा आर्यावलोकितेश्वरकर गलितक्षीरधाराभिः अन्धा पश्यन्तु रूपाणि शृण्वन्तु बधिराः सदा गर्भिण्यश्च प्रसूयन्तां मायादेवीव निर्व्यथः वस्त्रभोजनपानीयं स्रक्चन्दनविभूषणं मनोभिलसितं सर्वं लभन्तां हितसंहितम् भीताश्च निर्भयाः सन्तु शोकार्ता प्रीतिलाभिनः उद्विग्नाश्च निरुद्वेगा धृतिमन्तो भवन्तु च आरोग्यं रोगिणामस्तु मुच्यन्तां सर्वबन्धनात् दुर्बला बलिनः सन्तु स्निग्धचित्ता परस्परम् सर्वादिशः शिवा सन्तु सर्वेषां पथिवर्तिनां येन कार्येण गच्छन्ति तदुपायेन सिद्ध्यतु नौयानयात्रारूढाश्च सन्तु सिद्धमनोरथाः क्षेमेण कूलमासाद्य रमन्तां सह बन्धुभिः कान्तारोन्मार्गपतिता लभन्तां सार्थसङ्गतिम् आश्रमेण च गच्छन्तु चौरव्याध्यादिनिर्भयाः सुप्तमत्तप्रमत्तानां व्यध्वारण्यादिसङ्कटे अनाथबालवृद्धानां रक्षां कुर्वन्तु देवताः सर्वाक्षणविनिर्मुक्तः श्रद्धाप्रज्ञाकृपान्वितः आकाराचारसम्पन्नः सन्तु जातिस्मराः सदा भवन्त्वक्षयकोशाश्च यावद् गगनगञ्जवत् निर्द्वन्द्वा निरुपायासा सन्तु स्वाधीनवृत्तयः अल्पौजसश्च ये सत्त्वास्ते भवन्तु महोजसः भवन्तु रूपसम्पन्ना ये विरूपास्तपस्विनः या काश्चन स्त्रियो लोके पुरुषत्वं व्रजन्तु ताः प्राप्नुवन्तुच्चतां नीचा हतमाना भवन्तु च अनेन मम पुण्येन सर्वसत्त्वा अशेषतः
विरम्य सर्वपापेभ्यः कुर्वन्तु कुशलं सदा। बोधिचित्ता विरहिता बोधिचर्यापरायणः बुद्धै परिगृहीताश्च मारकर्म विवर्जिताः। अप्रमेयायुषस्यैव सर्वसत्त्वा भवन्तु ते नित्यं जीवन्तु सुखिता मृत्युशब्दोऽपि नश्यतु। रम्या कल्पद्रुमोद्यानैर्दिशः सर्वा भवन्तु च बुद्धबुद्धात्मजा कीर्णा धर्मध्वनिमनोहरैः। शर्करादिव्यपेता च समापाणितलोपमा मृद्वी च वैदुर्यमयी भूमिः सर्वत्र तिष्ठतु। बोधिसत्त्वमहापर्षन् मण्डलानि समन्ततः निषीदन्तु स्वशोभाभिर्मण्डयन्तु महीतलम्। पक्षिभ्यः सर्ववृक्षेभ्यो रश्मिभ्यो गगनादपि धर्मध्वनिरविश्रामं श्रूयतां सर्वदेहिभिः। बुद्धबुद्धसुतैर्नित्यं लभन्तां ते समागमं पूजामेघैरनन्तैश्च पूजयन्तु जगद्गुरुम्। देवो वर्षतु कालेन सस्यसम्पत्तिरस्तु च स्फीतो भवतु लोकश्च राजा भवतु धार्मिकः। सक्ता भवन्तु चौषध्यो मन्त्रा सिद्ध्यन्तु जापिनां भवन्तु करुणाविष्टा डाकिनी राक्षसादयः। मा कश्चिद्दुःखितः सत्त्वो मा पापी मा च रोगितः मा हीनः परिभूतो वा मा भूत् कश्चिच्च दुर्मनः। पाठस्वाध्यायकलिला विहाराः सन्तु सुस्थिताः नित्यं सत्सङ्गसामग्री सङ्घकार्यं च सिद्ध्यतु। विवेकलाभिनः सन्तु शिक्षाकामाश्च भिक्षवः कर्मण्यचित्ता ध्यायन्तु सर्वविक्षेपवर्जिताः। लाभिन्यः सन्तु भिक्षुण्यः कलहायासवर्जिताः भवन्त्वखण्डशीलाश्च सर्वे प्रव्रजितास्तथा। दुःशीला सन्तु संविघ्नः पापक्षयरताः सदा सुगतिर्लाभिनः सन्तु तत्र चाखण्डितव्रताः। पण्डिता संस्कृता सन्तु लाभिनः पैण्डपातिकाः भवन्तु शुद्धसन्तानः सर्वविख्यातकीर्तयः। अभुक्त्वा पायिकं दुःखं विना दुष्करचर्यया दिव्येनैकेन कायेन जगद्बुद्धत्वमाप्नुयात्। पूज्यन्तां सर्वसम्बुद्धः सर्वसत्त्वैरनेकधा अचिन्त्यबौद्धसौख्येन सुखिनः सन्तु भूयसा। सिद्ध्यन्तु बोधिसत्त्वानां जगदर्थं मनोरथः यच्चिन्तयन्ति ते नाथास्तत्सत्त्वानां समृद्ध्यतु। प्रत्येकबुद्धा सुखिनो भवन्तु श्रावकास्तथा देवासुरनरैर्नित्यं पूज्यमाना सगौरवैः। जातिस्मरत्वं प्रव्रज्य महं च प्राप्नुयां सदा
यावत् प्रमुदिता भूमिं मञ्जुघोषपरिग्रहात्। येन तेनासनेनाहं यापयेयं बलान्वितः विवेकवाससामग्रीं प्राप्नुयां सर्वजातिषु। यदा च द्रष्टुकामस्यां प्रष्टुकामश्च किञ्चन तमेव नाथं पश्येयं मञ्जुनाथमविघ्नतः। दशदिग्व्योमपर्यन्त सर्वसत्त्वार्थसाधने यथा चरति मञ्जुश्रीः सैव चर्या भवेन्मम। आकाशस्य स्थितिर्यावत् यावच्च जगतस्थितिः तावन्मम स्थितिर्भूयात् जगद्दुःखानि निघ्नतः। यत्किञ्चिज्जगतो दुःखं तत्सर्वं मयि पच्यताम्। बोधिसत्त्वशुभैः सर्वैर्जगत्सुखितमस्तु च। जगद्दुःखैकभैषज्यं सर्वसम्पत्सुखाकरं लाभसत्कारसहितं चिरं तिष्ठतु शासनम्। मञ्जुघोषं नमस्यामि यत्प्रसादान्मतिः शुभे कल्याणमित्रं वन्देऽहं यत्प्रसादाच्च वर्धते। कल्याणमित्रं वन्देऽहं यत्प्रसादाच्च वर्धते। कल्याणमित्रं वन्देऽहं यत्प्रसादाच्च वर्धते। इति श्री शान्तिदेव विरचिते बोधिचर्यावतारे बोधिपरिणामना नाम दशमः परिच्छेदः। सम्पूर्णोऽयं ग्रन्थः